सहस्रशीर्षा पुरुषाः सहस्राक्षा सहस्रपात् स भूमिं विश्वतो ऋत्वाङ् अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमाः अतो जायागश्च पुरुषः। पादोहस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदेत्पुरुषः पादोहस्येहाभवत पुनः। ततो विश्वङ्गव्यत्क्रामत् शासनानशने अभि तस्माद्विराळजायत विराजोऽधिपुरुषः। स जातो अत्यरिच्यत पश्चाद्भूमिमतो पुरः यत् पुरुषे।